ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समवस्थितम् ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समवस्थितम् दैवतैश्च समागम्य द्रष्टमभ्यागतो रणम् उपागम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहौ जपे नित्यौ अक्षयौ परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पातिगभस्थिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुगर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः भूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चि सप्त सप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भु स्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिर स्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्र शङ्खशिशिरनाशनः व्योमनाथस्तमो भेदी रुग्यजुर्सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीधी प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गळः सर्वतापनः रविर्विश्व महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तांडाय नमो नमः